सर्वे सावधानतया शृण्वन्तु। इतः परं किञ्चित् काठिन्यमस्ति, तत् काठिन्यं ध्यानेन शृण्वन्तु। 61 एकषष्टिः एकषष्टिः 62 द्विषष्टिः एवं त्रिषष्टिः 63 त्रिषष्टिः 64 चतुष्षष्टिः 65 पंचषष्टिः 66 षट्षष्टिः 67 सप्तषष्टिः 68 अष्टषष्टिः और अष्टाषष्टिः 69 नवषष्टिः ऊनसप्ततिः एकोनसप्ततिः 70 सप्ततिः अस्तु। एवमेव अग्रे एकसप्ततिः द्विसप्ततिः त्रिसप्ततिः चतुस्सप्ततिः अत्र एवमपि लेखितुं शक्यते, किञ्च सन्धि कृत्वा अपि लेखितुं शक्यते। अस्तु, एतत् सन्धिं कृत्वा एव लिखितमस्ति। ततः अग्रे पञ्चसप्ततिः षट्सप्ततिः सप्तसप्ततिः अष्टसप्ततिः और अष्टासप्ततिः अग्रे 79 नवसप्ततिः ऊनअशीतिः अशीतिः और एकोनअशीतिः अशीतिः एक ऊन अशीतिः
80 अशीतिः अग्रे 81 एकाशीतिः एकाशीतिः 82 द्वियुक्त अशीतिः संधिं कृत्वा एतत् जातम् अस्तु द्वियुक्त अशीतिः द्व्यशीतिः 83 83 त्र्यशीतिः 83 अग्रे पश्यन्तु अत्र किञ्चित् विशिष्टमस्ति 84 चतुरशीतिः चतुरशीतिः चतुर्थ अशीतिः 85 अग्रे षडाशीतिः सप्ताशीतिः अष्टाशीतिः 89 नवाशीतिः ऊननवतिः ऊननवतिः एकोननवतिः एकोननवतिः 90 नवतिः 91 एकनवतिः अग्रे द्विनवतिः त्रिनवतिः चतुर्नवतिः 94 चतुर्नवतिः अत्र वस्तुतः संधिं कृत्वा एव लेखनीयम् अस्तु अतः चतुर्नवतिः पञ्चनवतिः षण्णवतिः
96 षण्णवतिः षट्नवतिः संधिं कृत्वा षण्णवतिः सप्तनवतिः अष्टनवतिः अष्टानवतिः नवनवतिः 99 नवनवतिः एकोनशतम् ऊनशतम् 100 शतम् अस्तु एवं शतं समाप्तं वस्तुतः अत्र एतत् अवगन्तव्यं यत् यथा 96 अत्र संस्कृते एकं विशिष्टं तावत् आदौ षट् ततः नव आगमिष्यति आदौ षट् ततः नव संख्यायाः यत् द्वितीयम् अस्ति तत्र तदेव आदौ आगमिष्यति ततः परं यत् प्रथमम् अस्ति यथा आदौ संस्कृते षट् ततः नवतिः एतदेव अवगन्तव्यम् आदौ द्वितीयं यदस्ति तत् आदौ प्रथमं यदस्ति तत् अग्रे गमिष्यति अस्तु धन्यवादाः।